अस्य श्रीशनैश्चरकवचस्तोत्रमहामन्त्रस्य काश्यपऋषिः अनुष्टुप् छन्दः शनैश्चरो देवता शं बीजम् वां शक्तिः यं कीलकम् मम शनैश्चरप्रसादसिद्ध्यर्थे जपे विनियोगः। शनैश्चरः शिरो रक्षेत् मुखम् भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाम् गोनासिकाम् रक्षेत् कर्णम् मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभुः पातु मे हृदयम् कृष्णः कुक्षिम् शुष्कोदरस्तथा कटिम् मे विकटः पातु ऊरू मे घो। अस्य श्रीशनैश्चरकवचस्तोत्रमहामन्त्र